परमानन्दं कृष्णं वन्दे जगद्गुरुम् अशसि पुष्पसङ्काशं हारनोपुरशोभितं रत्नकङ्कण केयूरं कृष्णं वन्दे जगद्गुरुम् कुण्डलालकसंयुक्तं पूर्णचन्द्रनिवारणं विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरुम् मरुनादगन्धसंयुक्तं चारुहासं चतुर्भुजं बह्वीञ्चावचूडाकं कृष्णं वन्दे जगद्गुरुम् उत्फुल्लवर्णभद्राक्षं नीलजीमोदसन्निभं यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुम् रुक्मिणीशैलसंयुक्तं पीताम्बरशोभितम् अवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुम् गोपिकानां हृदयबन्धं कुङ्कुमार्चितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुम् श्रीवत्सान्तं मनोरस्तं मनोहारायणाधृतं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुम् कृष्णाष्टकमिदं पुण्यं प्रातरुद्राय यत्पठे कोटिजन्मकृतं पापं स्मरणेन विनश्यति कृष्णं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे మైక్ ఒక మాట మార్చండి అలా ఒక్కొక్కరికి రొటేట్ చేయండి ఆ మైక్ హ్యాండ్ మైక్ రొటేట్ చేయండి అలా ఒక్కొక్కరికి పాస్ చేయండి మైక్ ఈక్వల్ అవుతుంది